LibreOffice Impress प्रस्तुति मुद्रणम् इत्यस्मिन् स्पोकेन ट्यूटोरियल् मध्ये स्वागतम्। पाठेऽस्मिन् पठामः मुद्रणार्थं विविध पर्यायान्, स्लाइड्स्, हैण्डआउट्स्, नोट्स्, आउटलाइन च। अत्र वयम् उबुन्तु लिनक्स 10.4 LibreOffice सम्पुटसंस्करणं 334 च उपयुञ्ज्महे। कदाचित् वा भवता भवत्प्रस्तुतेः मुद्रणं करणीयं भवेत्, यथा भवता प्रस्तुतेः प्रतिकृतिः श्रोतृभ्यः अग्रिमसन्दर्भार्थं दातव्या भवेत्। तर्हि प्रथमं द्विर्नोदनेन अस्माकं सैम्पल इम्प्रेस् प्रस्तुतिम् उद्घाटयामः। प्रस्तुतिं मुद्रयितुं फाइल तथा च प्रिंट नुदतु, अथवा वयं कंट्रोल तथा च P एतौ कीलौ युगपत् नुदामः। जनरल तथा च ऑप्शन्स् इति टैब अंतर्गतं विन्यासं ज्ञातुं LibreOffice राइटर मालिकायां व्यूइंग एंड प्रिंटिंग डॉक्युमेंट्स् विषयकं ट्यूटोरियल् पश्यतु। जनरल टैब मध्ये प्रिंट अंतर्गते डॉक्युमेंट क्षेत्रे वयं इम्प्रेस् निमित्तं विविधान् अनन्यपर्यायान् पश्यामः। यथावश्यकम् अवसर्पिणीः मुद्रयितुं पर्यायाः एते अस्मान् उपकुर्वन्ति। स्लाइड्स्, हैण्डआउट्स्, नोट्स्, आउटलाइन च। वयं स्लाइड्स् पर्यायं चिनुमः। अधुना LibreOffice Impress टैब नुदामः। अत्र भवान् अवसर्पिणी भागौ चेतुं शक्नोति यान् भवान् मुद्रयितुम् इच्छति, वर्णम्, आकारं च। कंटेंट मध्ये स्लाइड नेम, डेट एंड टाइम, हिडन पेजेस् च चिनोतु। यथा नाम वर्णयति, एते अवसर्पिणी नाम, समयं, दिनाङ्कं, गुप्तपर्णानि च मुद्रयेयुः यदि स्युः। कलर मध्ये ग्रेस्केल चिनुमः। यथा नाम वर्णयति, अन्यपर्यायाः अवसर्पिणीं तत् मूलवर्णे श्वेतश्यामवर्णे वा मुद्रयेयुः। साइज़ मध्ये च फिट टू प्रिंटेबल पेज चिनुमः। भवान् स्वतः एव LibreOffice Impress टैबस्थान् अन्य साइज़ पर्यायान् परीक्षितुं शक्नोति। भवान् किन्निमित्तं मुद्रयति तत् मुद्रणस्य हेत्वनुगुणं पेज लेआउट टैब मध्ये विविध पर्यायाः सन्ति। चिन्तयतु, एकस्मिन् एव मुद्रितपर्णे भवान् बह्व्यः अवसर्पिणीः इच्छति, अतः पेज पर शीट चिनोतु। उत्सर्गेण इदं प्रतिपर्णम् एकाम् अवसर्पिणीं मुद्रयति। अत्र पर्णस्य लघु पूर्वदर्शनम् अस्ति। ड्रॉप डाउन बाणं नुदतु, तथा च प्रतिपर्णं मुद्रयितुं पर्णानां संख्यां चिनोतु। यदि भवान् 2 चिनोति तर्हि पूर्वदर्शने वयं पर्णद्वयं पश्यामः। यदि वयं 6 चिनुमः तर्हि पूर्वदर्शने वयं 6 पर्णानि पश्यामः। चेकिंग ड्रॉ अ बॉर्डर अराउंड ईच पेज पर्यायः मुद्रणसमये प्रत्येकं पर्णस्य कृते कृष्णसीमां निर्माति। अनेन पर्णम् अधिकम् आकर्षकं भवति। ब्रोशर इति अग्रिमपर्यायः अवसर्पिणीः पुस्तकरूपे मुद्रयितुम् उपकरोति, येन बन्धनं सुकरं भवेत्। तथापि अस्मिन् सन्दर्भे वयम् एतं पर्यायं न चिनुमः। भवान् अनन्तरं स्वतः एव एतं पर्यायं परीक्ष्येत। निश्चिनोतु यत् ऑप्शन्स् टैबस्थाः सर्वाः चयनिकाः चिताः न सन्ति। इमाः चयनिकाः विशिष्टहेतुनिमित्तं सन्ति, याः पाठेऽस्मिन् न चर्चयामः। अधुना प्रिंट पिञ्जं नुदतु। यदि मुद्रकः सम्यक् संरूपितः स्यात् तर्हि मुद्रकः मुद्रणम् आरभेत। अग्रे हैण्डआउट्स् पर्यायविषये पठामः। फाइल तथा च प्रिंट नुदतु। जनरल टैब मध्ये प्रिंट अंतर्गते डॉक्युमेंट क्षेत्रे हैण्डआउट चिनोतु। उत्सर्गेण एकस्मिन् पर्णे अवसर्पिणी चतुष्टयं भवति। उत्सर्गक्रमः च वामतः दक्षिणं, ततः अधः। एतत् प्रस्तुतये अत्र परिवर्तनं मास्तु। LibreOffice Impress टैब मध्ये भवान् प्राप्स्यति यत् साइज़ पर्यायाः चिताः न सन्ति इति। यतोहि मुद्रितपर्णस्य आकारः शीटस्थ अवसर्पिणी संख्यां, शीट आकारं च अवलम्बते। अधुना प्रिंट पिञ्जं नुदतु। यदि मुद्रकः सम्यक् संरूपितः स्यात् तर्हि तेन इदानीं मुद्रणम् आरब्धव्यम्। प्रथम अवसर्पिणीं प्रति गच्छेम, नोट्स् टैब नुदेम च। अत्र वयं नोट मध्ये टङ्कयामः। दिस् इस् अ सैम्पल नोट। अवसर्पिणी निमित्तं टङ्कितां टीपां मुद्रयितुं फाइल तथा च प्रिंट नुदतु। जनरल टैब मध्ये प्रिंट अंतर्गते डॉक्युमेंट क्षेत्रे नोट्स् पर्यायं चिनोतु। वामे पूर्वदर्शनं पश्यतु। इदम् अवसर्पिण्याः अधोभागे भवत् टङ्कितां टीपां दर्शयेत्। अधुना LibreOffice Impress टैब नुदतु। लक्षयतु, साइज़ पर्यायाः न उपलभ्यन्ते यदा वयं टीपां मुद्रयामः।
अधुना प्रिंट पिञ्जं नुदतु। यदि मुद्रकः सम्यक् संरूपितः स्यात् तर्हि तेन इदानीं मुद्रणम् आरब्धव्यम्। अन्ते प्रस्तुतिसमये शीघ्रसन्दर्भार्थम् अवसर्पिणीनां रूपरेखां मुद्रयितुं फाइल तथा च प्रिंट नुदतु। जनरल टैब मध्ये प्रिंट अन्तर्गते डॉक्युमेंट क्षेत्रे आउटलाइन पर्यायं चिनोतु। वामभागे पूर्वदर्शनपर्णं पश्यतु। इदं रूपरेखाम् अथवा अवसर्पिणी क्रमं तत् शीर्षकैः उपबिन्दुभिः च सह दर्शयति। अधुना लिब्रियोफिस इम्प्रेस् टैब नुदतु। पुनः लक्षयतु साइज़ पर्यायाः न उपलभ्यन्ते यदा वयं रूपरेखां मुद्रयामः। अधुना प्रिंट पिञ्जं नुदतु। यदि मुद्रकः सम्यक् संरूपितः तर्हि तेन इदानीं मुद्रणम् आरब्धव्यम्। अत्र ट्यूटोरियल इदं समाप्यते। अस्माभिः पठितं संक्षेपेण स्लाइड्स्, हैण्डआउट्स्, नोट्स्, आउटलाइन च। व्यापक परीक्षा। नूतन प्रस्तुतिं निर्मातु। केवलं द्वितीय अवसर्पिणीं मुद्रयतु। प्रथम अवसर्पिणी चतुष्टयं हैण्डआउट त्वेन मुद्रयतु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैण्डविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकेन ट्यूटोरियल गणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org इत्यत्र सम्पर्कं करोतु। स्पोकेन ट्यूटोरियल इति टॉक टू अ टीचर प्रकल्पभागः। असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतं। सम्पर्कार्थं धन्यवादाः।